Ram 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 Sarvebhyah. Welcome to class 27 of Bhagavata Bhava. Gurureva gatir gurumeva bhaje gurunaiva sahasmi namo gurave na guroh paramam shishurasmi guroh matirasti gurau mama pahi guro जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजोवारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। We had completed till verse 14 in the previous class for chanting. We shall continue with verse 15. Nitya Pai. Namo Namaha. Namo Namaha. Namo Namaha. Te Khila. Te Khila. Te Khila. Karanaya. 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 Nishkaranaya. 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 Adbhutakaranaya. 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 Sarvagamamnaya. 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 Maharnavaya. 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 Namopavargaya. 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 Parayanaya. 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 Namo Namaste. Namo Namaste. Namo Namaste. Akhila Karanaya. Akhila Karanaya. Akhila Karanaya. Nishkaranaya. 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 Adbhutakaranaya. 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 Sarvagamamnaya. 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 Maharnavaya. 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 Namopavargaya. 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 Parayanaya. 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 Namo Namaste Khilakaranaya. Namo Namaste Khilakaranaya. Namo Namaste Khilakaranaya. Nishkaranayadbhutakaranaya. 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 Sarvagamamnaya Maharnavaya. Sarvagamamnaya Maharnavaya. Sarvagamamnaya Maharnavaya. Namopavargaya Parayanaya. Namopavargaya Parayanaya. नमोपवर्गाय परायणाय। Whole verse. Tell. नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय। Very good. Gunaranichhanna. गुणारनिच्छन्न गुणारनिच्छन्न। Chidushmapaya. चिदूष्मपाय चिदूष्मपाय। Tatkshoba. तत्क्षोभ तत्क्षोभ। Vispurjita. विस्फूर्जिता विस्फूर्जिता। Manasaya. मानसाय मानसाय। नैष्कर्म्यभावेन। नैष्कर्म्यभावेन नैष्कर्म्यभावेन। विवर्जित। विवर्जित विवर्जित। आगम। आगम आगम। स्वयं प्रकाशाय। स्वयं प्रकाशाय स्वयं प्रकाशाय। नमस्करोमि। नमस्करोमि नमस्करोमि। गुणारणिच्छन्न। गुणारणिच्छन्न गुणारणिच्छन्न। चिदूष्मपाय। चेदूष्मपाय चेदूष्मपाय। तत्क्षोभ विस्फूर्जित। तत्क्षोभविस्फूर्जित तत्क्षोभविस्फूर्जित। मानसाय। मानसाय मानसाय। नैष्कर्म्यभावेन। नैष्कर्म्यभावेन नैष्कर्म्यभावेन। विवर्जितागम। विवर्जितागम विवर्जितागम। स्वयं प्रकाशाय। स्वयं प्रकाशाय स्वयं प्रकाशाय। नमस्करोमि। नमस्करोमि नमस्करोमि। गुणारणिच्छन्नचिदूष्मपाय। गुणारणिच्छन्नचिदूष्मपाय गुणारणिच्छन्नचिदूष्मपाय। तत्क्षोभविस्फूर्जितमानसाय। तत्क्षोभविस्फूर्जितमानसाय तत्क्षोभविस्फूर्जितमानसाय। नैष्कर्म्यभावेन। नैष्कर्म्यभावेन नैष्कर्म्यभावेन। विवर्जितागमस्वयं प्रकाशाय। विवर्जितागमस्वयं प्रकाशाय विवर्जितागमस्वयं प्रकाशाय। नमस्करोमि। नमस्करोमि नमस्करोमि। नैष्कर्म्यभावेन विवर्जितागमस्वयं प्रकाशाय नमस्करोमि। नैष्कर्म्यभावेन विवर्जितागमस्वयं प्रकाशाय नमस्करोमि। Once more. नैष्कर्म्यभावेन विवर्जितागमस्वयं प्रकाशाय नमस्करोमि। Try reciting the whole thing. गुणारणिच्छन्नचिदूष्मपाय तत्क्षोभविस्फूर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागमस्वयं प्रकाशाय नमस्करोमि। Good. मादृक्. मादृक् मादृक्। प्रपन्न पशुपाश. प्रपन्न पशुपाश प्रपन्न पशुपाश। विमोक्षणाय. विमोक्षणाय विमोक्षणाय। मुक्ताय. मुक्ताय मुक्ताय। भूरि करुणाय. भूरि करुणाय भूरि करुणाय। नमोलयाय. नमोलयाय नमोलयाय। स्वांशेन. स्वांशेन स्वांशेन। सर्वतनुभृत्. सर्वतनुभृत् सर्वतनुभृत्। मनसि प्रतीत. मनसि प्रतीत मनसि प्रतीत। प्रत्यग्दृशे. प्रत्यग्दृशे प्रत्यग्दृशे। भगवते. भगवते भगवते। बृहते नमस्ते. बृहते नमस्ते बृहते नमस्ते। मादृक्प्रपन्न. मादृक्प्रपन्न मादृक्प्रपन्न। पशुपाशविमोक्षणाय. पशुपाशविमोक्षणाय पशुपाशविमोक्षणाय। मुक्ताय भूरि करुणाय. मुक्ताय भूरि करुणाय मुक्ताय भूरि करुणाय। नमोलयाय. नमोलयाय नमोलयाय। स्वांशेन सर्वतनुभृत्. स्वांशेन सर्वतनुभृत् स्वांशेन सर्वतनुभृत्। मनसि प्रतीत. मनसि प्रतीत मनसि प्रतीत। प्रत्यग्दृशे भगवते. प्रत्यग्दृशे भगवते प्रत्यग्दृशे भगवते। बृहते नमस्ते. बृहते नमस्ते बृहते नमस्ते। मादृक्प्रपन्नपशुपाशविमोक्षणाय. मादृक्प्रपन्नपशुपाशविमोक्षणाय मादृक्प्रपन्नपशुपाशविमोक्षणाय। मुक्ताय भूरि करुणाय नमोलयाय. मुक्ताय भूरि करुणाय नमोलयाय मुक्ताय भूरि करुणाय नमोलयाय। स्वांशेन सर्वतनुभृन्मनसि प्रतीत. स्वांशेन सर्वतनुभृन्मनसि प्रतीत स्वांशेन सर्वतनुभृन्मनसि प्रतीत। प्रत्यग्दृशे भगवते बृहते नमस्ते. प्रत्यग्दृशे भगवते बृहते नमस्ते प्रत्यग्दृशे भगवते बृहते नमस्ते। स्वांशेन सर्वतनुभृन्मनसि प्रतीत. त्यग्दृशे भगवते बृहते नमस्ते। स्वांशेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते। स्वांशेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते। मादृक्प्रपन्न पशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय। स्वांशेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते। आत्मात्मज। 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 आप्तगृह। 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 वित्तजनेषु सक्तैः। वित्तजनेषु सक्तैः। वित्तजनेषु सक्तैः। दुष्प्रापणाय। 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 गुणसङ्ग। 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 विवर्जिताय। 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 मुक्तात्मभिः। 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 स्वहृदये। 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 परिभाविताय। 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 ज्ञानात्मने। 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 ज्ञाना, not the टकार, ज्ञानात्मने। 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 It feels like you're saying the tana. It is simple. Jnanatmane. Both na are the takara na only. Jnanatmane. ज्ञानात्मने। ज्ञानात्मने। Bhagavate. भगवते। भगवते। Nama Ishvaraya. नम ईश्वराय। नम ईश्वराय। Atmatmajapta. आत्मात्मजाप्त। आत्मात्मजाप्त। Grihavittajaneshu saktaihi. गृहवित्तजनेषु सक्तैः। गृहवित्तजनेषु सक्तैः। Dushprapanaya. दुष्प्रापणाय। दुष्प्रापणाय। Gunasangavivarjitaya. गुणसङ्गविवर्जिताय। गुणसङ्गविवर्जिताय। मुक्तात्मभिस्वहृदये। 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 परिभाविताय। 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 ज्ञानात्मने भगवते। ज्ञानात्मने भगवते। ज्ञानात्मने भगवते। नम ईश्वराय। नम ईश्वराय। नम ईश्वराय। आत्मात्मजाप्तगृहवित्तजनेषु सक्तैः। आत्मात्मजाप्तगृहवित्तजनेषु सक्तैः। आत्मात्मजाप्तगृहवित्तजनेषु सक्तैः। दुष्प्रापणाय गुणसङ्गविवर्जिताय। दुष्प्रापणाय गुणसङ्गविवर्जिताय। दुष्प्रापणाय गुणसङ्गविवर्जिताय। मुक्तात्मभिः स्वहृदये परिभाविताय। मुक्तात्मभिः स्वहृदये परिभाविताय। मुक्तात्मभिः स्वहृदये परिभाविताय। ज्ञानात्मने भगवते नम ईश्वराय। ज्ञानात्मने भगवते नम ईश्वराय। ज्ञानात्मने भगवते नम ईश्वराय। आत्मात्मजाप्तगृहवित्तजनेषु सक्तैः दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय। यन्धर्मकाम। यं धर्मकाम। यं धर्मकाम। अर्थविमुक्ति। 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 कामाः। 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 भजन्त इष्टाम्। भजन्त इष्टां। भजन्त इष्टां। गतिमाप्नुवन्ति। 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 किन्त्वाशिषः। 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 रात्यपि। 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 देहमव्ययम्। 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 करोतु मे। करोतु मे। करोतु मे। अदभ्रदयः। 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 विमोक्षणम्। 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 यन्धर्मकामार्थ। यं धर्मकामार्थ। यं धर्मकामार्थ। विमुक्तिकामाः। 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 भजन्त इष्टाम्। भजन्त इष्टां। भजन्त इष्टां। गतिमाप्नुवन्ति। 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 किन्त्वाशिषः। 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 रात्यपि देहमव्ययम्। रात्यपि देहमव्ययम्। रात्यपि देहमव्ययम्। करोतु मेदभ्रदयः। करोतु मेदभ्रदयः। करोतु मेदभ्रदयः। विमोक्षणम्। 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 यन्धर्मकामार्थविमुक्तिकामाः। यं धर्मकामार्थविमुक्तिकामाः। यं धर्मकामार्थविमुक्तिकामाः। भजन्त इष्टां गतिमाप्नुवन्ति। भजन्त इष्टां गतिमाप्नुवन्ति। भजन्त इष्टां गतिमाप्नुवन्ति। किन्त्वाशिषो रात्यपि देहमव्ययम्। हित्वा शिशोरात्यपि देहमव्ययम्। हित्वा शिशोरात्यपि देहमव्ययम्। करोतु मे दभ्रदयो विमोक्षणम्। करोतु मे दभ्रदयो विमोक्षणम्। करोतु मे दभ्रदयो विमोक्षणम्। यन्धर्मकामार्थविमुक्तिकामाः भजन्त इष्टां गतिमाप्नुवन्ति। किं त्वा शिशोरात्यपि देहमव्ययम्। करोतु मे दभ्रदयो विमोक्षणम्। Good. I will recite the five verses that we have completed today. नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोऽपवर्गाय परायणाय गुणारणिच्छन्नचिदूष्मपाय तत्क्षोभविस्फूर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागमस्वयं प्रकाशाय नमस्करोमि। मादृक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरिकरुणाय नमोलयाय स्वांशेन सर्वतनुभृन्मनसि प्रतीतप्रत्यग्दृशे भगवते बृहते नमस्ते। आत्मात्मजाप्तगृहवित्तजनेषु सक्तैः दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय। यन्धर्मकामार्थविमुक्तिकामाः भजन्त इष्टां गतिमाप्नुवन्ति। किं त्वा शिशोरात्यपि देहमव्ययं करोतु मे दभ्रदयो विमोक्षणम्।